गणपति अथर्वशीर्षभारम्भः। श्रीगणेशाय नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुं स्वस्तनो विरिविषेम देवहितं यदायुः। ॐ स्वस्ति नः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूर्वा विश्ववेदाः स्वस्ति न तारक्षो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नाथ श्री गणपतिर्शीर्षव्याख्यासामः। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात्मासि नित्यं नीतं वचमि सत्यं वचमि अवत्वं मामवतारम् अवधूतारम् अवधातारम् अवधातारम् अवानुजानमशिष्यम् अपश्चात्तात् पुरस्तात् उत्तरात्तात् दक्षिणात्तात् चोर्धात्तात् अवधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। ॐ सर्वं जगदिदं तत्त्वजायते सर्वं जगदिदं तत्त्वतिष्ठति सर्वं जगदिदं त्वयैलेमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नभः त्वं चत्वारि वाक्प्रदानि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं पूर्वस्वरं गणादिं पूर्वमुच्चार्य वर्णादिं तदन्तरम् अनुस्वारपरतरः अर्धेन्दुदुलसेतं तारेण रुद्धमेतदोमनस्वरूपं ककारो पूर्वरूपं कारो मध्यमरूपम् अनुस्वारचान्तरूपं बिन्दुत्तररूपं नादसन्धानं सहिता सन्देः सैषा गणेशविद्यः गणकऋषिः नित्युतगायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ॐ एकदन्तं चतुरास्तं भाषणं कुशधारिणं गदं च वरदं अस्तिर्बिभ्राणं शकध्वजं रक्तं लम्बोदरं शुल्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताम्लं रक्तपुष्पे सुपूजितम् अविर्भूतं च सृष्टादो प्रकृते पुरुषात् परम् एवं ध्यायेतो नित्यं सुयोगी योगिनां नरः। नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्तेऽस्तु लम्बोदराय गदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ इदन्तशीर्षयोदिते स ब्रह्मभूयाय कल्पते स सर्वतः सुखमेधते सर्वनिर्वाते स पञ्चमहापापात् प्रमुच्यते सायं धियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुज्यानो पापो भवति सर्वात्राधिपविघ्नो भवति धर्मार्थकामोक्षं च विन्दति विदर्थमशिष्याय न देयं यो यदि मोदास्यति पापीया न भवति सहस्रवर्तनाद् यं यं कामदिति तं तमनेन साधेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्नामश्नं जपति स विद्यावान् भवति इत्यर्थवर्णवाक्यं ब्रह्मद्यावर्णं विद्यात् न विवेति कदाचिदिति यो दुर्वाङ्कुरेरेजति स वैश्रवणोपमो भवति यो लाञ्छेरेजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यसाद्य समिद्भिर्यजति स सर्वं लभते
अष्टो ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रे महानद्या प्रतिमा सन्निधौ वाजप्ता सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद भवति स सर्वविद भवति एवं वेदेत्युपनिषद ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं वसेमाक्षवीर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंवासुष्टुनविवसेमदेवहितं यदायुः ॐ स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति नः पूर्णा विश्ववेदाः स्वस्ति न तारक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्ति